अथ शनैश्चरकवचम्। ॐ अस्य श्रीशनैश्चरकवचमहामन्त्रस्य काश्यपऋषिः अनुष्टुप्छन्दः। शनैश्चरो देवता शं बीजं नं शक्तिः। मम कीलकं मम शनैश्चरग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः करन्यासः। शां अंगुष्ठाभ्यां नमः, शीं तर्जनीभ्यां नमः, शूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, शौं कनिष्ठिकाभ्यां नमः, शः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः। शां हृदयाय नमः, शीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हुं, शौं नेत्रत्रयाय वौषट्, शः अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं, वरदं भीमदंष्ट्रं च नीलांगं वरभूषणं, नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं, ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथान्वितं, मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं, कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं, सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरशिरो रक्षेन्मुखं भक्तार्तिनाशनः, कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः, कृष्णाङ्गो नासिकां रक्षेत् कर्णं मे च शिखण्डिजः, भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः, पातु मे हृदयं कृष्णः कुक्षिं शुष्कोधरस्तथा, कटिं मे विकटः पातु ऊरू मे घोररूपवान्, जानुनी पातु मे दीर्घो जङ्घे मे मङ्गलप्रदः, गुल्भौ गुणाकरः पातु पादौ मे पङ्गुपादकः, सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। फलश्रुतिः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्।